श्री दत्तप्रथना चतुष्कं समस्तदोषशोषणं स्वभक्तचित्ततोषणं निजाश्रितप्रपोषणं यतीश्वराग्र्यभूषणं तरईशिरो विभूषणं प्रदर्शिता तद्भूषणं भजे त्रिजङ्गतैषणं विभुं विभूतिभूषणं समस्तलोककारणं समस्तजीवधारणं समस्तदुष्टमरणं कुबुद्धिशक्तिचारणं भजद्भयात्रिधारणं भजत्कुकर्मवारणं हरिं स्वभक्ततारणं नमामि साधुचारणं नमाम्यहं मुदास्पदं निवारिताखिलापदं समस्तदुःखतापदं मुनीन्द्रवन्दितेपदं यदञ्चितार्थरामदं विहाय नित्यसम्मदं प्रयान्ति नैव तेऽपिदं मुहुर्भजन्ति चावतं प्रसीद सर्वचेतने प्रसीद बुद्धिचेतने स्वभक्तनिकेतने सदाम्बुदुःखशातने त्वमेव मे प्रसूर्मता त्वमेव मे प्रभो पिता त्वमेव मे किलेखिता तदोखिलातितोवितं त्वमेव मे किलेखिता तदोखिलातितोवितं त्वमेव मे किलेखिता तदोखिलातितोवितम्। ఇది శ్రీ వాసుదేవానంద సరస్వతి విరచితం శ్రీ దత్తప్రార్థనా చతుష్కం సంపూర్ణం। ధన్యవాదः।